श्रीः श्रीगणेशाय नमः। श्रीगुरुभ्यो नमः। ॐ नमः श्रीपुरसुन्दर्यै। अथ लघुस्तवः प्रथमः श्रीबालाविंशतिस्तवः अथवा श्रीबालालघुस्तवराजः लघुस्तवः इत्यपि नामान्तरम्। लघुभट्टारकाख्य अथवा कालिदासविरचितः ऐन्द्रस्येव शरासनस्य ददति मध्ये ललाटं प्रभां शौक्लीं कान्ति मनुष्णगौरिव शिरस्या तन्वती सर्वतः। एषासौ त्रिपुरा ह्यदि द्युतिर्विष्णुंशोः सदाः स्थिता छिन्दान्नः सहसा पदैश्रीभिरघं ज्योतिर्मयी वाग्मयी या मात्रा त्रिपुसी लता तनुलसत्तन्तुति स्पर्धिनी वाग्बीजे प्रथमे स्थिता तव सदां तां मन्महे ते वयं। शक्तिः कुण्डलिनीति विश्वजननव्यापार बद्धोद्यमां ज्ञात्वेत्थं न पुनः स्पृशन्ति जननी गर्भेर्बकत्वं नराः। दृष्ट्वा सम्भ्रमकारी वस्तु सहसा ये इति व्याहतं येनाकूतवशादपीह वरदे बिन्दुं विनाप्यक्षरं तस्यापि ध्रुवमेव देवि तरसा जाते तवानुग्रहे। वाचः सूक्तिसुधारसद्रवमुचो निर्यान्ति वक्त्राम्बुजात् यन्नित्ये तव कामराजमपरं मन्त्राक्षरं निष्कलं तत्सार सस्वतमित्यवैति विरलः कच्चिदुद्धश्चेद्भुवि। आख्यानं प्रतिपर्व सत्यतपसो यत्कीर्तयन्तो द्विजाः प्रारम्भे प्रणवस्पद प्रणयितं नीतोच्चरन्ति स्फुटं यत्सद्यो वचसां प्रवृत्तिकरणे दृष्टप्रभावं बुधैः। तातीर्येकमहं नमामि मनसा द्वदीजमिन्दुप्रभम् अस्त्वैर्होऽपि सरस्वती मनुगतो जाड्यां भुवि चित्तये गौः शब्दो गिरिवर्धते सनियतं योगं विना सिद्धिदः। एकैकं तव देवि बीजमनघं सव्यञ्जनाव्यञ्जनं कूटस्थं यदि वा पृथक् क्रमगतं यद्दा स्थितं व्युत्क्रमात् यं ये काममपेक्षयेन विधिना केनापि वा चिन्तितं जप्तं वा सफलीकरोति सहसा तं समस्तं नृणां। वामे पुस्तकधारिणीमभयदां साक्षस्रजं दक्षिणे भक्तेभ्यो वरदानपेशलकरां कर्पूरकुन्दोज्ज्वलाम् उज्जृम्भाम्बुजपत्रकान्ति नयन स्निग्ध प्रभालोकिनीं ये त्वामम्बना शीलयन्ति मनसा तेषां कवित्वं कुतः। ये त्वां पाण्डुरपुण्डरीकपटलस्पष्टाभिरामप्रभां सिञ्चन्तीम् अमृतद्रवैरिव शिरो ध्यायन्ति मूर्तिस्थिताम् अश्रान्तं विकटस्फुटाक्षरपदां निर्यान्ति वक्त्राम्बुजा तेषां भारति भारती सुरसरित्कल्लोललोलोर्मिवत्। ये सिन्दूरपरागपुञ्जपिहितां त्वत्तेजसा ध्यामिमां मुर्वीं चापि विलीनया वकर सप्रस्तारमग्रामिव पश्यन्ति क्षणमप्यनन्यमनसस्तेषामनङ्गज्वर क्लान्तास्रस्तकुरङ्गशावकदृशो वश्याः भवन्ति स्फुटम् चच्चत्काञ्चनकुण्डलात् गदधरामाबद्धकाञ्चीस्रजं ये त्वां चेतसि तद्गते क्षणमपि ध्यायन्ति कृत्वा स्थिरां तेषां वेश्मसु बिभ्रमादहरः स्वारी भवत्यश्चिरं माद्यत्कुञ्चरकर्णतालतरलाः स्थैर्यं भजन्ते श्रियः। आर्भट्या शशिखण्डमण्डितजटाजूटां नृपुण्डस्रजं बन्धूकप्रसवारुणाम्बरधरां प्रेतासनाद्यासिनीं जातोऽप्यप्लपरीक्षदे चितिभुजां सामान्यमात्रे कुले निःशेषा वणिचक्रवर्तिपदवीं लब्ध्वा प्रतोपोन्नतः यद्विद्याधरबृन्दवन्दितपदः श्रीवत्स राजो भवेत् देवी त्वच्चरणाम्बुज प्रणतिजः सोऽयं प्रसादोदयः। चण्डी त्वच्चरणाम्बुजार्चनविधौ बिल्वीदलोल्लण्टुन त्रुट्कण्टककोटिभिः परिचयं येषां न जग्मुकराः ते दण्डाकुशचक्रचापकुलिशा श्रीवत्स मत्स्याङ्कितैर्जायन्ते पृथिवीभुजः कथमिवाम्भोजप्रभैः पाणिभिः विप्राः चोणिभुजे विशस्ततिदरे श्रीराज्यमध्वासवैः त्वां देवी त्रिपुरे परापरमयीं सन्तर्प्य पूजाविधौ यां यां प्रार्थयते मनः स्थिरधियां तेषां त एव ध्रुवं तां सिद्धिम् आप्नोति तरसा विघ्नैर्विघ्नीकृताः शब्दानां जननी त्वमत्र भुवने वाग्वादिनी उच्यसे
त्वत्तः केशव वासव प्रभृतयोऽप्यविर्भवन्ति स्फुटं लीयन्ते खलु यत्र कल्पविरमे ब्रह्मादयस्तेऽप्यमी सात्वं काचिदञ्चिन्त्यरूपमहिमा शक्तिः परागीयसे देवानां त्रितयं त्रयी हुतभुजां शक्तित्रयं त्रिस्वरा त्रैलोक्यं त्रिपदी त्रिपुष्करमतो त्रिब्रह्मवर्णाश्रयः यत्किञ्चित् जगति त्रिधा नियमितं वस्तु त्रिवर्गामकं तत्सर्वं त्रिपुरेति नाम भगवत्यन्वेति ते तत्त्वतः लक्ष्मीराजकुले जयां रणबिव क्षेमाङ्करी मध्वनि क्रव्यादद्वीपसर्पबाजिशबरीं कान्तारदुर्गे गिरौ भूतप्रेतपिशाचम्बुकभये स्मृत्वा महाभैरवीं व्यामोहे त्रिपुरां तरन्ति विपदस्ताराञ्च तोलप्लवे माया कुंडलिनी क्रिया मधुमती काली कला मालिनी मातंगी विजया जया भगवती देवी शिवा शांभवी शक्ति शंकर वल्लभा त्रिनयना वाग्वादिनी भैरवी ह्रींकारी त्रिपुरा परापरमयी माता कुमारी इत्यसि आयीप्लव वितैर परस्पर युतै द्वित्रिक्रमाद्यच्चरैः काद्यैः शान्तगतैः स्वरादिभिरतो चान्तैश्च तै सस्वरैः नामानि त्रिपुरे भवन्ति खलु यात्यन्तगृहाणि तेभ्यो भैरवपत्नी विंशतिसहस्रेभ्यः परेभ्यो नमः बोद्धव्या निपुणं बुधैः स्तुतिरियं कृत्वा मनस्तद्गतं भारत्याश्रिपुरेत् यनन्यमनसो यत्राद्य वृत्ते स्फुटम् एकदद्वित्रिपदक्रमेण कथितस्तत्पद संकाक्षरैर्मन्त्रोद्वार विधिर्विशेषसहितः सत्सम्प्रदायान्वितः सावध्यं निरवध्यमस्तु यदि वा किं वानया चिन्तया नूनं स्तोत्रमिदं पठिष्यति जनो यस्यास्ति भक्तिस्त्वयि सच्चिन्त्यापि लघुत्वमात्मनि दृढं सञ्जायमानं हठात् त्वद्भक्त्या मुखरीकृतेन रचितं यस्मान्मयापि स्फुटम् इति श्रीधर्माचार्यकृतौ श्रीपञ्चस्तव्यां लघुस्तवः प्रथमः समाप्तः। चर्चास्तवो द्वितीयः। ओं नमः श्रीपुरसुन्दर्यै आनन्दसुन्दरपुरन्दरमुक्तमाल्यं मौलौ हटेन निहितं महिषासुरस्य पादाम्बुजं भवतु मे विजयाय मञ्चु मञ्जीरसिञ्जितमनोहरमम्बिकायाः सौन्दर्यविभ्रमभुवो भुवनाधिपत्य सम्पत्तिकल्पतरवश्रीपुरे जयन्ति एते कवित्व कुमुदप्रकारावबोध पूर्णेन्दवस्त्वयि जगज्जननि प्रणामाः देवी स्तुतिव्यतिकरे कृतबुद्धयस्ते वाचस्पति प्रभृतयोऽपि जडी भवन्ति तस्मान्निसर्गजडिमा कथमोहमत्र स्तोत्रं तव त्रिपुरतापनपत्रीकर्तुं मातस्तथापि भवतीं भवती व्रताप विच्चित्तये स्तुतिमहार्णवकर्णधारः स्तोतुं भवानि स भवच्चरणारविन्द भक्तिग्रह किमपि मां मुखरी करोति सूते जगन्ति भवती बिभर्ति जागर्ति तक्षयकृते भवती भवानी मोहं बिनत्ति भवती ऋणद्वि लीलायितं जयति चित्रमिदं भवत्याः यस्मिन् मनागपि नवाम्बुजपत्रगौरी गौरी प्रसादमधुरां दृशमाददासि तस्मिन् निरन्तरमनङ्गर शरावकीर्ण सीमन्ति नीननयना सन्ततयः पतन्ति सीमन्तिनीनयन सन्ततयः पतन्ति पृथ्वीभुजोऽप्युदयन प्रवरस्य तस्य विद्याधर प्रणतिचुम्बितपादपीठः यच्चक्रवर्ति पदवी प्रणयः स एष त्वत्पादपङ्कजरजः कनजप्रसादः कल्पद्रुमप्रसव कल्पितचित्रपूजा मुद्दीपित प्रियतमामदर रक्तगीतं नित्यं भवानि भवतीमुपवीणयन्ति विद्याधराः कनकशैलगृहेषु लक्ष्मीवशीकरणकर्मणि कामिनीना माकर्षणव्यतिकरेषु च सिद्धमात्रः निरन्द्रमोहति मिरच्चिदुरप्रदीपो देवी त्वदङ्घ्रिजनितो जयति प्रसादः देवी त्वदङ्गणनकररत्नभुवो मयूकाः प्रत्यग्रमौक्तिकरुचो मुदमुद्वहन्ति सेवानतिव्यतिकरे सुरसुन्दरीणां सीमन्तसीम्नि कुसुमस्तव कायितं यैः मूर्तिस्फुरत्
तत्तु हि नदीदिति दीप्तिदीप्तं मध्ये ललाटममरायुधर चित्रं ह्यच्चक्रचुम्बिहुत बुक्खणि कानुरूपं ज्योतिर्यदेतदिदमम्ब तव स्वरूपं रूपं त्वर स्फुरितचन्द्रमरीचिगौर मां लोकते शिरसि वागदि दैवतं यः निस्सीमसूक्तिरचनामृतनिर्भरस्य तस्य प्रसादमधुराः प्रसरन्ति वाचः सिन्दूरपांसु पटलच्चरितामिवद्यां त्वत्तेजसा जतुरसस्रपितामि ऊर्वीं यः पश्यति क्षणमपि त्रिपुरे विहाय व्रीडां मृडानि सुदृशस्तमनुद्रवन्ति मातुर्मुहूर्तमपि यः स्मरति स्वरूपं लाक्षारसप्रसरतन्तु निभं भवत्याः ध्यायन्त्यनन्यमनसस्तमनङ्गतप्ताः प्रद्युम्नसीम्नि सुभगवत्वगुणं तरुण्यः योऽयं चकास्ति गगनार्णवरत्रमिन्दु योर्यं सुरासुरगुरुः पुरुषः पुराणः यद्वा ममर्दमिदमन्दकसूदनस्य देवी त्वमेव तदिति प्रतिपादयन्ति इच्छानुरूपमनुरूपगुणप्रकर्षं सङ्कीर्षिणी त्वमनुसृत्य यदा बिभर्षि जायेत स त्रिभुवनैकगुरुस्तदानीं देवः शिवोऽपि भुवनत्रयसूत्रधारः रुद्राणि विद्रुममयीं प्रतिमामिवि मां ये चिन्तयन्त्यरुणकान्तिमनन्यरूपं तानेत्यपक्ष्मलदृशः प्रसभं भजन्ते कण्ठावसक्तमृदुबाहुलतास्तरुण्यः त्वद्रूपमुल्लसितदण्डिमपुष्परक्तमुद्भावयेन्मदनदैवतमक्षरं यः तं रूपहीनमपि मन्मथ निर्विशेष मालोकयन्त्युरुणितम्बरास्तरुण्यः ध्यातासि हैमवति येन हिमां सुरश्मि मालामुलद्युतिरकल्मषमानसेन तस्या विलम्बनमनवद्यमनल्पकल्पं मल्पैर्दिनैः सृजसि सुन्दरि वाग्विलासम् आधारमारुतनिरोधवशेन येषां सिन्दूररञ्जित सरोजगुणानुकारी दीतं ह्यदि स्फुरति देवी वपुस्त्वदीयं ध्यायन्ति तानिह समीहित सिद्धसाध्याः त्वामैन्द्रवीमिव कलामनुबालदेश मद्भासिताम्बरतलामवलोकयन्तः सद्यो भवानि सुधियः कवयो भवन्ति त्वं भावनाहितधियां कुलकामधेनुः त्वां व्यापिनीति समना इति कुण्डलीति त्वां कामिनीति कमलेति कलावतीति त्वां मालिनीति ललितेऽप्यपराजितेति देवी स्तुवन्ति विजयेति जयेत्युमेति ये चिन्तयन्त्यरुणमण्डलमध्यवर्ति रूपं तवाम्ब नवयावक पङ्कपिङ्गं तेषां सदैव कुसुमायुधबाणभिन्न वक्षस्थला मृगदृशो वशगा भवन्ति उत्तप्तहेमरुचिरे त्रिपुरे पुनीः चेतश्चिरन्तनमगौगवनं लुनीः कारागृहे निगडबन्धनपीडितस्य त्वत्संस्मृतौ झटिति मे निगडासृटन्तु शर्वाणि सर्वजनवन्दितपादपद्मे पद्मच्छदच्छ विडम्बितनेत्रलक्ष्मीः निष्पापमूर्तिजनमानसराजहंसि हंसि त्वमापदं मनेकविधां जनस्य त्वत्पादपङ्कजरजः प्रणिपातपूतैः पुण्यैरनल्पमतिभिः कृतिभिः कवीन्द्रैः क्षीरक्षपाकरदुकूलहिमावदाता कैरप्यवापि भुवनत्रितयेऽपि कीर्तिः त्वद्रूपैकनिरूपण प्रणयाति बन्धो दृशोस्त्वगुणग्रामाकर्णनरागिता श्रवणयोत्स्वत्संस्मृतिश्चेतसि त्वत्पादार्चनचातुरी करयुगे त्वत्कीर्तनं वाचि मे कुत्रापि त्वदुपपासनव्यसनिता मे देवी मा शाम्यतु उद्यामकामपरमात्त सरोजषण्ड चण्डद्युतिर्द्युतिमुपासित षट्प्रकारं मोहद्विपेन्द्रकदनोद्यतबोधसिंहं लीलागृहं भगवतीं त्रिपुरां नमामि गणेशवटुकस्तुता रतिसहायकामान्विता स्मरा वरविष्ठरा कुसुमबाणैर्युता अनङ्गकुसुमादिभिः परिवृता च सिद्धैश्रीभिः कदम्बवनमध्यगा त्रिपुरसुन्दरी पातु नः यः स्तोत्रमेतदनुवासरमीश्वरायाः श्रेयस्करं पठति वा यदि वा शृणोति तस्यै स्फीतं फलति राजबिरीडतेऽसौ जायेत स प्रियतमो हरिणेक्षणानां ब्रह्मेन्द्ररुद्रहरिचन्द्रसहस्ररश्मि स्कन्दद्विपाननहुता
वन्दिताश्म वन्दिताये वागीश्वरी त्रिभुवनेश्वरी विश्वमातः रन्तर्बहिश्च कृतसंस्थितये नमस्ते इति श्रीधर्माचार्यकृतौ श्रीपञ्चस्तव्यां चर्चास्तवो द्वितीयः समाप्तः तवः। ओं देवी त्र्यम्बकपत्नी पार्वती सती त्रैलोक्यमातः शिवे शर्वाणि त्रिपुरे मृडानि वरदे रुद्राणि कात्यायिनी भीमे भैरवी चण्डी शर्वरि काले कालक्षये शूलिनी त्वत्पादप्रणतानन्यमनसः पर्याकुलान् पाहि नः। उन्मत्ता इव सग्रहा इव विषव्यासक्तमूर्छा इव प्राप्तप्रौढमदा इवाति विरहग्रस्ता इवार्ता इव ये ध्यायन्ति हि शैलराजतनयां धन्यास्त एकाग्रत रत्यक्तोपाधि विवृत रागमनसो ध्यायन्ति वामभ्रुवः। देवी त्वां सकृदेव यः प्रणमति चोणीभृतस्थं नम या जन्मस्फुरदण्डितपीठविलुटत्कोटिच्छटाः यत्स्वामार्चति सोर्चसे सुरगणैर्यः स्तौति स स्तूयते यस्त्वां ध्यायति तं स्मरणार्ति विदुरा ध्यायन्ति वामभ्रुवः। ध्यायन्ति ये क्षणमपि त्रिपुरे ह्यदि त्वां लावण्ययौवनधनैरपि विप्रयुक्ताः ते विस्फुरन्ति ललितायतलोचनानां चित्तैकभित्तिलिखितप्रतिमाः पुमांसः। एतं किं नु दृशा पिबाम्युत विशाम्य स्याङ्गमङ्गैर्निजैः किं वामो निगलाम्यलेन सहसा किं वैकतामाश्रये तस्येत्थं विवशो विकल्पघटनाकूतेन योषिञ्जनः किं तद्यन्न करोति देवि हृदये यस्य त्वामावर्तसे विश्वव्यापिनि यत्त्वदीश्वर इति स्थानावनन्याश्रयः शब्दः शक्तिरिति त्रैलोकजननी त्वयैव तत्यस्तितिः इत्थं सत्यपि शक्नुवन्ति यदिमाः क्षुद्रा रुजो बाधितुं त्वद्भक्तानपि न चिनोषि च रुषा तद्देवी चित्रं महत् इन्दोर्मध्यगतां मृगाङ्कसदृशच्छायां मनोहारिणी पाण्डुत्फुल्लसरोरुहसनगता स्निग्धप्रदीपच्छविं वर्षन्तीममृतं भवानी भगवतीं ध्यायन्ति ये देहिनस्ते निर्मुक्तरुजो भवन्ति विपदः प्रोज्यन्ति तान्दूरतः पूर्णेन्दोः शकलैरिवाति बहलैः पीयूषपूरैरिव क्षीरब्धैर्लहरीभरैरिव सुधापङ्कस्य पिण्डैरिव प्रालेयैरिव निर्मितं तव वपुर्ध्यायन्ति ये श्रद्धया चित्रान्तनिर्हातार्तितापविपदस्ते सम्पदं बिभ्रति ये संस्मरन्ति तरलां सहसोलसन्ति त्वां ग्रन्थि पञ्चकविदं तरुणार्कशोनं रागान्वे बहलरागिनी मञ्चयन्ति कृत्स्नं जगदद्यति चेतसि तान् मृगाक्षः लाक्षारसस्रपितपङ्कजतन्तुतन्वीमन्तः स्मरन्त्युनिदिनं भवतीं भवानी यस्तं स्मर प्रति मम प्रतिमस्वरूपा नेत्रोत्पलैर्मृगदृशो भृशमर्चयन्ति स्तुमस्त्वां वाचमव्यक्तां हिमकुन्देन्दुरोषिचं कदम्बमालां बिभ्राणां पादतललम्बिनीं मूर्धीन्दोः सितपङ्कजासनगतां प्रालेयपाण्डुद्विषं वर्षन्तीममृतं सरोरुहभुवो वक्त्रेऽपि रन्ध्रेऽपि च अच्छिन्ना च मनोहरा च ललिता चातिप्रसन्नापि च त्वामेव स्मरतां स्मरारारिदयिते वाक् सर्वतो बल्गति तदा तीष्टान् भोगात् क्षपयति रिपून् हन्ति विपदो दहत्या दिव्यादिक्षमयति सुखानि प्रतनुते हठादन्तर्दुःखं दलयति पिनष्टीष्टविरहं स्कृध्याता देवी किमिव निरवध्यं न कुरुते यस्त्वां ध्यायति वेत्ति विदन्ति जपत्यालोकते चिन्तयत्यन्वेति प्रतिपद्यते कलयति स्तौत्याश्रयत्यर्चति यच्च त्रयम्बकवल्लभे तव गुणानाकर्णयत्याधार तस्य श्रीनर्गृहादपैति विजयस्तस्याग्रतो धावति किं दुःखं धनुजदलिनी श्रियतेन स्मृतायां काका कीर्तिः कुलकमलिनी
ख्यायतेन स्तुतायां काकासिद्धिः सुरवरनुते प्राप्यते नार्चितायां कंकं योगं त्वयि चिनुते चित्तमालाम्बितायां ये देवी दुर्धरकृतान्मुखान्तरस्था ये काली कालगण पाशानितान्तबद्धाः ये चण्डी चण्डगुरुकल्मष सिन्धुमग्रा स्तन्यासि मोचयसि तारयसि स्मृतैव लक्ष्मी वशीकरणचूर्ण सहोदराणि त्वत्पादपङ्कजजांसि चिरं जयन्ति यानि प्रणाममिलितानि नृणां ललाटे लुम्पति दैव लिखितानि दुरक्षराणि रे मूढाः किमयं मृतैव तपसा कायः परिक्लिश्यते यज्ञैर्वा बहुदक्षिणैः किमितरे क्रियांते गृहाः भक्तिश्चेद विनाशिनी भगवती पादद्वयी सेव्यता मुन्निद्रां बुरुहात पत्र सुभगा लक्ष्मी पुरोधावती याचे न कंचन कंचन वंचयामि सेवे न कंचन निरस्त समस्त दैत्यः लक्ष्मणं वसे मधुरमत्नि भजे वरत्री देवी यदि स्फुरति मे कुलकामधेनुः शब्द ब्रह्ममयी स्वच्छे देवी त्रिपुरसुन्दरी यथाशक्ति जपं पूजा गृहाण परमेश्वरी नन्दन्तु साधकाः सर्वे विनश्यन्तु विदूषकाः अवस्था शाम्भवी मेस्तु प्रसन्नोस्तु गुरुः सदा दर्शनात् पापशमनी जपान् मृत्युविनाशिनी पूजिता दुःख दौर्भाग्यहरा त्रिपुरसुन्दरी नमामि यामिनी नाथलेखालङ्कृतकुन्तलां भवानी भवसन्ताप निर्वापण सुधा नदीं मंत्रहीनं क्रियाहीनं विधिहीनं च यद्गतं त्वया तत् क्षम्यतां देवी कृपया परमेश्वरी इति श्रीधर्माचार्यकृतौ श्री पंचस्तव्यां घटस्तवः तृतीयः समा ओं पंचस्तव्य अमम्बास्तवः चतुर्थः ओं यामा मनन्ति मुनयः प्रकृतिं पुराणीं विद्येति यां श्रुतिरहस्य विदो वदन्ति तामर्दपल्लवितशङ्कररूपमुद्रां देवी मनन्य शरणः शरणं प्रपद्ये अम्बस्तवेषु तव तावद कर्तुकानि कुण्ठी भवन्ति वचसामपि गुम्फनानि डिम्बस्य मे स्तुतिरसाव समञ्जसापि वात्सल्यनिघ्नहृदयां भवतीं दिनोति व्योमेति बिन्दुरिति नाथ इतीन्दुलेखा रूपेति वाग्भवतनूरिति मातृकेति निष्यन्दमानसुखबोधसुधास्वरूपा विद्योतसे मनसि भाग्यतां जनानाम् आविर्भवत् पुलकसन्तदिभिः शरीरैर्निष्यन्दमानसलिलैर्नवनैश्च नित्यं वाग्भिश्चगद्गतपदाभिरुपासते ये पादौ तवाम्ब हृदयेषु त एव धन्याः वक्त्रं यदुद्यतमभिष्टुतये भवत्या स्तुभ्यां नमो यदपि देवि शिरः करोति चेतश्च यत्त्वयि परायणमम्बतानि कस्यापि कैरपि भवन्ति तपो विशेषैः मूलालवालकुहरादुदिता भवानी निर्भिद्य षट्सरसिजानि तडिल्लतेव भूयोऽपि तत्र विशसि ध्रुवमण्डलेन्दु निष्यन्दमान परमामृततोयरूपा दग्धं यदा मदनमेकमनेकदा ते मुग्धकटाक्षविधिरङ्कुरयाञ्चकार दत्ते तदा प्रभृतिदेवि ललाटनेत्रं सत्यं ह्रियेव मुकुलीकृतं विमौलिः अज्ञातसम्भवमनाकलितान्ववायं भिक्षुं कपालिनमवास समद्वितीयं पूर्वं करग्रहणमङ्गलतो भवत्याः शम्भुं क एव बुबुधे गिरिराजकन्ये चर्माम्बरं च शवभस्मविलेपनं च भिक्षाटनं च नटनं च परेतभूमौ वेतालसंहति परिग्रहता च शम्भो शोभां बिभर्ति गिरिजे तव साचर्यात् कल्पोपसंहरणकेलिषु पण्डितानि चण्डानि खण्डपरशोरिपि ताण्डवानि आलोकनेन तव कोमलितानि मात लास्यात्मना परिणमन्ति जगद्विभूत्यै जन्तोरपश्चिमतनोः सति कर्म साम्ये निशेषपाटपटलच्छिदुरानिमेषात् कल्याणि दैशिककटाक्षसमाश्रयेण कारुण्यतो भवसि शाम्भव वेददीक्षा मुक्ता विभूषणवती नवविद्रुमाभा यच्चेतसि स्फुरसि तारकितेव सन्ध्या एकः स एव भुवनत्रयसुन्दरीणां कन्तर्पतां व्रजति पञ्चशरीभिनापि ये भावयन्त्यमृतबाहिभिरंशुजा प्राप्यायमान भुवनामृत
ఈశ్వరీం త్వాం ते लङ्घयन्ति ननु मातरलङ्घनीयां ब्रह्मादिभिः सुरवरैरपि कालकक्ष्यां यः स्फाटिकाक्षगुणपुस्तककुण्डिकाढ्यां व्याख्यासमुद्यतकरां शरदिन्दुशुभ्रां पद्मासनां च हृदये भवतीमुपास्ते मातः स विश्वकवितार्किकचक्रवर्ती बर्हावतं सयुत बर्बरकेशपाशां गुञ्जावलीकृतगणस्तनहारशोभां श्यामां प्रवालवदनां सुकुमारहस्ता त्वामेव नौमि शबरीं शबरस्य जायाम् अदेन किं नवलताललितेन मुग्धे क्रीतं विभो परुषमर्दमिदं त्वयेति आलीजनस्य परिहासवचांसि मन्ये मन्दस्मितेन तव देवि जडीभवन्ति ब्रह्माण्डबुद्धतकदम्बकसङ्कुलोऽयं मायोदधिर्विविधदुःखतरङ्गमालः आश्चर्यमम्ब झटिति प्रलयं प्रयाति त्वद्ध्यानसन्ततिमहावडवामुखाग्रौ दाक्षायणीति कुटिलेति गुहारणीति कात्यायनीति कमलेति कलावतीति एका सती भगवती परमार्थतोऽपि संदृश्यसे बहुविधाननुनर्तकीव आनन्दलक्षणमनाहतनाम्नि देशे नादात्मना परिणतं तव रूपमीशे प्रत्यङ्मुखेन मनसा परिचीयमानं शंसन्ति नेत्रसल्लैः पुलकैश्च धन्याः त्वं चन्द्रिका शशिनितिग्मरुचौ रुचिस्त्वं त्वं चेतनासि पुरुषे पवने बलं त्वं स्वादुतासि सलिले शिखिनि त्वमूष्मा निस्सारमेव निखिलं त्वदृते यदि स्यात् ज्योतिषि यद्दिवि चरन्ति यदन्तरिक्षं सूते पयांसि यदहिर्धरणीं च दत्ते यद्वाति वायुरणलोलदुदर्चिरास्ते तत्सर्वमम्ब तव केवलमाज्ञयैव सङ्कोचमिच्छसि यदा गिरिजे तदानीं वाक्तर्कयोस्त्वमसि भूमिरनामरूपा यद्वा विकासमुपयासि यदा तदानीं त्वन्नामरूपगणना सुकुरी भवन्ति भोगाय देवि भवतीं कृतिनः प्रणम्य भ्रूकिङ्करीकृतसरोजगृहा सहस्राः चिन्तामणि प्रचयकल्पितकेलि शैले कल्पद्रमुपवन एव चिरं रमन्ते हन्तुं त्वमेव भवसि त्वददीनमीशे संसारतापमखिलं दयया पशूनां वैकर्तनीकिरणसंहतिरेव शक्ता धर्मं निजं शमयितुं निज एव वृष्ट्या शक्तिः शरीरमधिदैवत मन्तरात्मा ज्ञानं क्रियाकरणमासन जालमिच्छा ऐश्वर्यमायतनमावरणानि च त्वं किं तन्न यद्भवसि देवि शशाङ्कमौलेः भूमौ निवृत्तिरुदिता पयसि प्रतिष्ठा विद्यानले मरुति शान्तिरतीतशान्ति व्योमीन्ति याः किल कलाः कलयन्ति विश्वं तासां विदूरतरमम्ब पदं त्वदीयं यावत् पदं पदसरोजयुग्मं त्वदीयं नङ्गीकरोति हृदयेषु जगच्चरण्ये तावद्विकल्पजटिला कुटिलप्रकारा स्तर्कग्रहाः समयिनां प्रलयं न यान्ति यद्देवयान पितृयान विहारमेके कृत्वा मनः करणमण्डलसार्वभौमं याने निवेश तव कारणपञ्चकस्य पर्वाणि पार्वती नयन्ति निजासनत्वं शूलासु मूर्तिषु मही प्रमुखासु मूर्ते कस्याश्चनापि तव वैभवमम्बयस्याः पत्या गिरामपि न शक्यते एव वक्तुं सासी स्तुता किल मयेति चितव्यं कालाग्निकोटिरुचिमम्ब षडद्वशुद्धौ वाप्लावनेषु भवतीम् अमृतौघवृष्टिं श्यामां गणस्तनतटां सकलीकृतौ च ध्यायन्त एव जगतां गुरवो भवन्ति विद्यां परां कतिचिदम्बरमम्बकेचि दानन्दमेव कतिचिञ्च मायां त्वां विश्वमाहुरपरे भयमामनाम साक्षादपारकरुणं गुरुमूर्तिमेव कुवल यदलनीलं बर्बरश्रीदकेशं पृथुतरकुचभाराक्रान्तक्रान्तावलग्रं किमिह बभुविरुक्तैस्त्वस्वरूपं परं नः सकलभुवनमातः सन्ततं सन्निधत्ताम् इति श्रीधर्माचार्यकृतौ श्रीपञ्चस्तव्याम् अम्बास्तवः चतुर्थः समाप्तः।
सकलजननीस्तवः पञ्चमः। ॐ अजानन्तो यान्ति क्षयमवशमन्योन्यकलहैरमी मायाग्रन्थो तव परिलुटन्तः समयिनः जगन्मातर्जन्मज्वरभयतमः कौमुदी वयं नमस्ते कुर्वाणाः शरणमुपयामो भगवतीं वचस्तर्कागम्य स्वर सपरमानन्द विभव प्रबोधाकाराय द्युति तुलित नीलोत्पलरुचे शिवस्याराध्याय स्तनभर विनम्नाय सततं नमो यस्मै कस्मैचन भवतु मुग्धाय महसे लुटद्गुजाहारस्तनभरन मन्मध्यलतिका मुदच्छन्दर्माम्बः कणगुणित नीलोत्पलरुचां शिवं पार्थत्राणप्रवण मृगयाकारगुणितं शिवामन्वज्ञान्तीं शवरमहमन्वेन्मि शबरीं मितः केशाकेशिप्रदननि प्रदननिधनास्तघटना बहुश्रद्धा भक्तिप्रणयविषया चाप्तविदयः प्रसीद प्रत्यक्षी भव गिरिसुते देहि शरणं निरालम्बं चेतः परिलुटति पारिप्लवमिदं शुनां वा ब्रह्मेर्वा खगपरिषदो वा यदशनं कदा केन क्वेति क्वचिदपि न कश्चित् कलयति अमुष्मिन् विश्वासं विजहि हिममाह्नाय वपुषि प्रपद्ये ताश्चेतः सकलजननीमेव शरणम् अनादन्ता भेदप्रणयरसिकपि प्रणयिनी शिवस्यासीर्यत्वं परिणयविदौ देवी गृहिणी सवित्री भूतानामपि यदुदभूः शैलतनया नदेतत्संसारप्रणयन महानाटकसुखं ब्रुवन्त्येके तत्त्वं भगवति सदन्ये विदुरसत्परे मातः प्राहुस्तव सदसदन्ये सुखवयः परेणैतत् सर्वं समभिदधते देवी सुधियस्तदेतत्त्वन्मायाविलसितमशेषं ननु शिवे कोटिज्योतिर्द्युतिदलित षड्ग्रन्थिगहनं प्रविष्टं स्वाधारं पुनरपि सुधावृष्टिवपुषा किमप्यष्टां त्रिशङ्किरणसकलीभूतमनिशं भजे दामश्यामं कुचपर्णतं बर्बरकचं चतुष्पत्रान्तः षड्दलभगपुटान्तस्त्रिवलय स्फुरद्विद्युद्रुमणि नियुताबद्युतीयते षडष्ट्रं विद्वादौ दशदलमत द्वादशदलं कालाश्रं च द्वयंश्रं गतवती नमस्ते गिरिसुते कुलं केचित् प्राहुर्वपुरकुलमन्ये तव बुधाः परे तत्संवेदं समधिदधते कौलमपरे चतुर्नामशेषामुपरि किमपि प्राहुरपरे महामाये तत्त्वं तव कृतुममि निश्चिनुमहे षडद्वारण्यानीं प्रलयरविकोटिप्रतिरुचा भस्मीकृत्य स्वपदकमलप्रह्नशिरसां वितन्वानः शैवं किमपि वपुरिन्दीवररुचिः कुचाभ्यामानं नः शिवपुरुषकरो विजयते प्रकाशानन्दाभ्यां विदितचरीं मध्यपदवीं प्रविश्यद्वैतदृष्टं रविशशिसमाख्यं कवलयन् प्रविश्योर्ध्वं नादं लयदहनभस्मीकृतकुलः प्रसादात्ते जन्तुः शिवमकुलमम्ब प्रविशति प्रियङ्गुष्यामाङ्गी मरुणतरभासः किसलयां सुमन्मीलान्मुक्ताफलबहुलनैवेद्यकुसुमां स्तनन्द्वन्द्वस्वारस्तबकनमितां कल्पलतिकां सकृद्यायन्तस्त्वां ददति शिवचिन्तामणिपदं षडाधारावर्तैरपरिमितमन्त्रोर्मिपटलैर्चालन्मुद्रा फेनैर्बहुविदलसद्दैवत जशैः क्रमस्रोतोभिस्त्वं वहसि परनादामृतनदी भवानी प्रत्यग्रा शिवचिदमृताब्धिप्रणयिनी महीपातो वह्निष्वसनवियदात्मेन्दुरविभिर्वपुर्भिग्रस्तां शैरपि तव कियानम्बमहिमा अमूल्या लोक्यन्ते भगवति न कुत्राप्यनुतरा मवस्तां
प्राप्तानि त्वयि तु परमव्योम वपुषि मनुष्यास्तिर्यञ्चो मरुत इति लोकत्रयमिदं भवां बोधौमग्रं त्रिगुणलहरी कोटिलुटितां कटाक्ष चेदन्नकवचन तव मातः करुणया शरीरी सद्योऽयं व्रजति परमानन्दतनुमतां कलां प्रज्ञामाद्यां समयमनुभूतिं समरसां गुरुं पारम्पर्यं विनयमुपदेशं शिवकथां प्रमाणं निर्वाणं परममध्ये भूतिं परगुहां विधिं विद्यामाहुः सकलजननीमेव मुनयः प्रलीने शब्दौके तदनुविरते बिन्दुविभवे ततस्तत्त्वे शाष्टध्वनिभिरनुपादिन्त्युपरते श्रिते शाक्ते पर्वण्यनुकलितञ्चिन्मात्रगहनां स्वसंवित्तिं योगी रसयति शिवाख्यां परतनुं परानन्दाकारां निरवधि शिवैश्वर्यवपुषं निराकाराज्ञानप्रकृतिमनवच्छिन्नकरुणां सवित्रीं भूतानां निरतिशयधामास्पदपदां भवो वा मोक्षो वा भवतु भवतीमेव भजतां जगत्कात्ये कृत्वा तमपि हृदये तच्च पुरुषे पुमांसं बिन्दुस्तं तमपि परनादाख्यगहने तदेतज्ञानाख्ये तदपि परमानन्दविभवे महाव्योमाकारे त्वदनुभवशीलो विजयते विद्ये वेद्ये विविधसमये वेदजननी विचित्रे विश्वाद्ये विनयसुलभे वेदकुलिके शिवाज्ञे शीलस्ते शिवपदवदान्ये शिवनिधे शिवे मातर्मह्यं त्वयि वितरभक्तिं निरुपमां विधेर्मुण्डं हत्वा यदकुरुत पात्रं करतले हरिं शूलप्रोतं यदगमयदं साभरणताम् अलचक्रे कण्ठं यदपि गरले नम्बगिरीशः शिवस्तायाः शक्तेस्तदिदमखिलं ते विलसितं विरिञ्चाख्या मातः सृजसि हरिसंज्ञा त्वमवसि त्रिलोकीं रुद्राख्या हरसि विददासीश्वरदशाम् भवन्ति साधक्या शिवयसि च पाशोगदलिनी त्वमे वैकानेका भवसि कृति त्वमेवैकानेका भवसि कृतिभेदैर्गिरिसुतेः मुनीनां चेतोभिः प्रमृदितकषायैरपि मनागशक्ये संस्पृष्टुं मुनीनां चेतोभिः प्रमृदितकषायैरपि मनागशक्ये संस्पृष्टुं चकितचकितैरम्ब सततं श्रुतीनां मूर्धानः प्रकृतिकठिनाः कोमलतरे कथं ते विन्दन्ते पदकिसलये पार्वतीपदं तडिद्वल्लीं नित्याममृतसरितं पाररहितां मलोत्तीर्णां ज्योत्स्रां प्रकृतिमगुणग्रन्थिगहनां गिरां दूरां विद्यामविनतकुचां विश्वजननी पर्यन्तां लक्ष्मीमभिदधति सन्तो भगवतीं शरीरं चित्यम्बः प्रभृतिरचितं केवलमिदं सुखं दुःखं चायं कलयति पुमांश्चेतन इति स्फुटं जानानोऽपि प्रभवति न देहि रहयितुं शरीराहङ्कारं तव समयबाह्नो गिरिसुते पिता माता भ्राता सुह्यदनुचरः सद्मगृहिणी वपुः पुत्रो मित्रं धनमपि यदा मां विजहति तदा मे बिन्धाना सपति भयमोहान्तमसं महाज्योत्स्रे मातर्भव करुणया सन्निधिकरी सुता दक्षस्यादौ किल सकल मातस्त्वमुदभूः सदोषं तं हित्वा तदनु गिरिराजस्य तनया अनाद्धन्ता शम्भोरपृथगपि शक्तिर्भगवती विवाहाञ्जायासीत्यः चरितं वेत्ति तव कः कणास्त्वद्दीप्तीनां रविशशिकृशानुप्रभृतयः परं ब्रह्मक्षुद्रं तव नियतमान्दकणिका शिवादिचित्यन्तं त्रिबलयतनोः सर्वमुदरे तवास्ते भक्तस्य स्फुरसि ह्यदि चित्रं भगवती त्वया यो जानीते रचयति भवत्यैव सततं
वेच्छत्यम्ब त्वमसि निखिला यस्य तनवः गतः साम्यं शम्भुर्भुवहति परमं व्योम भवति तथाप्येवं हित्वा विहरति शिवस्येति किमिदं पुरः पश्चादन्तर्बहिरपरिमेयं परिमितं परं स्थूलं सूक्ष्मं सकुलमकुलं गुह्यमगुहं दवीयो नेदीयः सदिति विश्वं भगवती सदा पश्यन्त्याज्ञां वहसि भुवनक्षोभजननी मयूकाः पुष्णीव ज्वलन इव तद्दीप्तिकणिकाः पयोधौ कल्लोलप्रतिहतमहिन्नीव पृषतः उदेत्योदेत्याम्ब त्वयि सह निजैस्तात्विककुलैर्भजन्ते तत्त्वौगाः प्रशममनुकल्पं परवशाः विदुर्विष्णुर्ब्रह्मा प्रकृतिरनुरात्मादिनकरः स्वाभावो जैनेन्द्रः सुगतमुनिराकाशमनिलः शिवः शक्तिश्चेति श्रुतिविषयतां तामुपगतां विकल्पैरेभिस्त्वामाभिदधति सन्तो भगवती प्रविश्य स्वं मार्गं सहजदयया दैशिकदृशा षडद्वद्वान्तौगचिद्दुरगणनातीतकरुणां परानन्दाकारां सपदि शिवयन्तीमपि तनुं स्वात्मात्मानं धन्याश्चिरमुपलभन्ते भगवतीं शिवस्त्वं शाक्तस्त्वं त्वमसि समया त्वं समयिनी त्वमात्मा त्वं दीक्षा त्वमयमणिमादिर्गुणगणः अविद्या त्वं विद्या त्वमसि निखिलं त्वं किमपरं पृथक्तत्वं त्वत्तो भगवति न वीक्षामः इमे असङ्ख्यैः प्राचीनैर्जननी जननैः कर्मविलया गते जन्मन्यन्तं गुरुवपुषमासाद्य गिरिशम् अवाप्याज्ञां शैवीं क्रमतनुरपि त्वां विदितवा न्ययेयं त्वत्पूजास्तुतिविरचनेनैव दिवसान् यत् षट्पत्रं कमलमुदितं तस्य या कर्णिकाख्या योनिस्तस्याः प्रतितमुदरे यत्तदोङ्कारपीठम् तस्मिन्नान्तः कुचभरणतां कुण्डलीतः प्रवृत्तां श्यामाकारं सकलजननीं सन्ततं भावयामि भुवि पयसि कृशानो मारुते के शशाङ्के सवितारि यजमानेभ्यष्टदा शक्तिरेका वहति कुचभराभ्यां या विनम्नापि विश्वं सकलजननी सा त्वं पाहि मामित्यवश्यम् इति श्रीधर्माचार्यकृतौ श्रीपञ्चस्तव्यां सकलजननीस्तवः पञ्चमः समाप्तः इति पंचस्तवी समाप्ता।